तामर शिरस्तटे रत्नदीप्ति तुया विभासि चरणा भुजयुग्ममीशम् अर्हन्ते मुन्नते पदे पदे माभिनम्ये तन्मूर्ति शोधदाभिषेक विधिं करेसि। अत पौराणिक वंदनायाम पूर्वाचार्य कमल सकल छार्थम भाव पूजा वंदना स्तव समेतम श्री पंच महागुरु भक्ति सरकाय सर्गम कुर्व्यम। या कृतिमास्दितरा प्रतिमा जिनस्य संस्नापयन्ति पुरभूतमुखादयष्टा सद्भावलब्धि समयादिनिमित्तयोग तत्त्वेवमुज्ज्वल धिया कुसुमं क्षिपामि, दिव्य पुष्पांजलि क्षिपामि। श्री बनाए श्रीपीठ क्लप्ते विशदाक्षितोदयी श्रीप्रस्तरे पूर्णशशाङ्ककल्पै श्रीवर्तके चन्द्रमसीति वार्तां सत्यापयन्ते श्रेयां लिखामि। ॐ ह्रीं श्रीकारलेखनं करोमि। पांडिक शिला पर हाथ लगाएं। कनकाद्रिनिभं कम्रं पावनं पूर्णकारणं स्थापयामि परम पीठम जिनस्माये भक्तिता। ॐ ह्रीं परम पीठ स्थापनं करोमि। भगवान की जय। सभी लोग बैठे रहेंगे। जयकार। अरे चामर सुधर पण पीठ कुंभ तल ध्वजा तप निवारक भूषिताग्रे वर्धसे नंदि जय पाठ पदाबिलिभि सिंहासने जिन भवन्तमहं श्रयामि। विश्वादिषु जन्माप्तौ जिन चर्चितान् स्थापयामि अभिषेकाय भक्त्या पीठे महोत्सव। ओम ह्रीं श्री धर्तमान भगवान पांडिक शिला पीठे सिंहासने तिष्ठ तिष्ठ तिष्ठ। हे भगवान, नमोस्तु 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 भगवान। तीर्थे कृष्ण परिवर्य विधौ सुरेन्द्र क्षीराब्धिवारिभिरपुरयदुग्ध तास्यां दृशानिव विभावयतार्णीया संस्थापये कुसुमचन्दनभूषिताग्रान् शातकुम्भ्य कुम्भोदान् क्षीराब्धिस्तुपूरितान् स्थापयामि जिनस्नाने चन्दनादिषु चर्चितान्। ॐ ह्रीं चतुष्कोणेषु चतुष्कलश स्थापनं करोमि। अर्घले आनंदे निरेभर शुरै परमादिगानै वादित्रपुरे जय शक्तिकला प्रशस्तै उद्गीयमाने जगति पतिकीर्तिमेनां पीठस्थलीं वसुविधार चर्योल्लसामि। ॐ ह्रीं पीड़िताय जिनाई अर्घम निर्पामति स्वाहा। एक ना प्रबन्ध निगणैरपि हीनतप्त गत्वापि भक्तिवशदा परमादिदेव तमसीय कल्मष गणोन्मथनाय देव शुद्धोदकै रविनयामि महाभिषेकम्। ॐ ह्रीं श्रीं क्लीं ऐं अर्हं वं मम हं शं तं पं वं वं मं मं हं हं सं सं तं तं पं पं झं झं झिं झिं छिं छिं द्रां द्रां द्रीं द्रीं द्रावय द्रावय नमोरते भगवते श्रीमते पवित्र तलजनुजति स्वाहा। तीर्थोत्तम भवै नीरै क्षीरवादिरूपकै स्नप्यामि सुजन्माप्तान् जनान् सर्वार्थ सिद्धितान्। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलिनि स्नापमिति स्वाहा। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलिनि स्नापमिति स्वाहा। ॐ ह्रीं श्री विश्वादि। वीरान्तान् जलिन स्नापमिति स्वा सकल भुवननाथं तब जनेन्द्रं सुरेन्द्रै रविष्माप्तं स्नातकं स्नाप्य यद्विश्वारामिना प्रधातु भुक्ति सन्मुक्ति लक्ष्मी ॐ ह्रीं श्री विश्वादि वीरान्तान् जलिन स्नापमिति स्वा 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 ॐ ह्रीं श्री विश्वादि वीरान्तान् जलिन स्नापमिति स्वाहा। जी अमित जैन, सुमन जैन, आयुषी जैन, गोल्डी, अरहंत यश, समस्त गदिया परिवार और रिंकेश जैन, लतिका जैन, ग्रंथ जैन, माही जैन, क्रियान जैन, कायान जैन, दिलीप चंद जी, बगेरिया परिवार, खामेरा, बांसवाड़ा, समस्त परिवार की मंगल भावना 108 रिद्धियों के द्वारा 108 कलश प्रारंभ करते हैं। ओम यरम सुंदर शरीर विशेषणुक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जले निष्पामति स्वाहा। ओम रम सुगंधित बप्पू विशेषणुक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जले निष्पामति स्वाहा। ओम रम श्वेत रहित विशेषणुक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जले निष्पामति स्वाहा। ओम रम मलमूत्र रहित विशेषणुक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय जले नमः। निष्पामति स्वाहा। ओम रम हितवित वचन सहित विशेषणुक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय जले नमः। निष्पामति स्वाहा। ओम रम अतुल बल विशेषणुक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय जले नमः। निष्पामति स्वाहा। ओम रम श्वेत रक्त विशेषणुक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय जले नमः। निष्पामति स्वाहा। ओम रम अष्टाधिक सहस्र लक्षण विशेषणयुक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय जले नमः। निष्पामति स्वाहा। ओम रम समचतुर संस्थान विशेषणयुक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय जले नमः। निष्पामति स्वाहा। ओम रम वज्र विषभ नाशनम विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय जले नमः। निष्पामति स्वाहा। ओम रम सुरक्षता विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय जले नमः। निष्पामति स्वाहा। ओम रम आकाश गमन विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय जले नमः। निष्पामति स्वाहा। ओम रम चतुर्मुख विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय जले नमः। निष्पामति स्वाहा। ओम रम दया दृष्टि विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय जले नमः। निष्पामति स्वाहा। ओम रम उपसर्ग रहित विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय जले नमः। निष्पामति स्वाहा। ओम रम कबलाहार रहित विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय जले नमः। निष्पामति स्वाहा। ओम रम संपूर्ण कला विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जले निष्पामति स्वाहा। ओम रम नख केश वृद्धि रहित विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय जले नमः। निष्पामति स्वाहा। ओम रम अपलक दृष्टि विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय जले नमः। निष्पामति स्वाहा। ओम रम छाया रहित विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय जले नमः। निष्पामति स्वाहा। ओम रम सर्वभाषा विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय जले नमः। निष्पामति स्वाहा। ओम रम मैत्री भाव विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय जले नमः। निष्पामति स्वाहा। ओम रम दिशा निर्मलता विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय जले नमः। निष्पामति स्वाहा। ओम रम निर्मल आकाश विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय जले नमः। निष्पामति स्वाहा। ओम रम सर्व ऋतु फल विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय जले नमः। निष्पामति स्वाहा। ओम रम निर्मल भूमि विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय जले नमः। निष्पामति स्वाहा। ओम रम स्वर्ण कमल विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय जले नमः। निष्पामति स्वाहा। ओम रम सुगंधित पवन विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय जले नमः। निष्पामति स्वाहा। ओम रम जय ध्वनि विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय जले नमः। निष्पामति स्वाहा। ओम रम गंधोदक वृष्टि विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय जले नमः। निष्पामति स्वाहा। ओम रम कंटक भूरहित विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय जले नमः। निष्पामति ओम स्वाहा। रम पंच आश्चर्य विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय जले नमः। निष्पामति स्वाहा। ओम रम धर्म चक्र विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय जले नमः। निष्पामति ओम स्वाहा। रम अष्टमंगल विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय जले नमः। निष्पामति ओम रम स्वाहा। अशोक वृक्ष विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय जले नमः। निष्पामति ओम स्वाहा। रम सिंहासन विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय जले नमः। निष्पामति स्वाहा। ओम रम भामंडल विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय जले नमः। निष्पामति स्वाहा। ओम यरम छत तत्व विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय जले नमः। निष्पामति स्वाहा। ओम यरम चतुर्षष्टि चामर विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय जले नमः। निष्पामति स्वाहा। ओम रम पुष्प वृष्टि विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय जले नमः। निष्पामति स्वाहा। ओम रम द्वंद्व विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय जले नमः। निष्पामति स्वाहा। ओम रम दिव्य ध्वनि विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जले निष्पामति ओम स्वाहा। रम अनंत ज्ञान विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय जले नमः। निष्पामति स्वाहा। ओम रम अनंत दर्शन विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय जले नमः। निष्पामति स्वाहा। ओम रम अनंत सुख विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय जले नमः। निष्पामति स्वाहा। ओम रम अनंत बल विशेषण युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय जले नमः। निष्पामति स्वाहा। ओम रम अवधि ज्ञान बुद्धि रिद्धि युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय जले नमः। निष्पामति स्वाहा। ओम रम मन पर ज्ञान बुद्धि रिद्धि युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय जले नमः। निष्पामति स्वाहा। ओम रम केवल ज्ञान बुद्धि रिद्धि युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय जले नमः। निष्पामति। पुष्पान्ते स्वाहा। ओम ह्रं बीज बुद्धि रिद्युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय जले नमः। निष्पान्ते स्वाहा। ओम ह्रं कोष्ठ बुद्धि रिद्युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय जले नमः। निष्पान्ते ओम स्वाहा। ह्रं पदानुषाण बुद्धि रिद्युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय जले नमः। निष्पान्ते स्वाहा। ओम ह्रं सविन्नि संसु तद्बुद्धि रिद्युक्त श्री मुनिसुनाथ जिनेन्द्राय जले नमः। निष्पान्ते स्वाहा। ओम ह्रं दूर स्वादित बुद्धि रिद्युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय जले नमः। निष्पान्ते ओम स्वाहा। ह्रं दूर घणत बुद्धि रिद्युक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय जले नमः। निष्पान्ते ओम स्वाहा। ह्रं दूर स्मृत बुद्धि रिद्युक्त श्री मुनिसुनाथ जिनेन्द्राय जले नमः। निष्पान्ते स्वाहा। ओम ह्रं दूरदर्शित बुद्धि रिद्युक्त श्री मुनिसुनाथ जिनेन्द्राय जले नमः। निष्पान्ते स्वाहा। ओम ह्रं दस पूर्वत बुद्धि रिद्युक्त श्री मुनिसुनाथ जिनेन्द्राय जले नमः। निष्पान्ते स्वाहा। ओम ह्रं चतुर्दश पूर्वत बुद्धि रिद्युक्त श्री मुनिसुनाथ जिनेन्द्राय जले नमः। निष्पान्ते स्वाहा। ओम ह्रं अष्टांग महानिमित्त बुद्धि रिद्युक्त श्री मुनिसुनाथ जिनेन्द्राय जले नमः। निष्पान्ते स्वाहा। ओम ह्रं प्रज्ञा श्रमणत्व बुद्धि रिद्युक्त श्री मुनिसुनाथ जिनेन्द्राय जले नमः। निष्पान्ते स्वाहा। ओम ह्रं प्रत्येक बुद्धि रिद्युक्त श्री मुनिसुनाथ जिनेन्द्राय जले नमः। निष्पान्ते ओम स्वाहा। ह्रं वादित्य बुद्धि रिद्युक्त श्री मुनिसुनाथ जिनेन्द्राय जले नमः। निष्पान्ते स्वाहा। ओम ह्रं अणिमा विज्ञ रिद्युक्त श्री मुनिसुनाथ जिनेन्द्राय जले नमः। निष्पान्ते स्वाहा। ओम ह्रं महिमा विज्ञ रिद्युक्त श्री मुनिसुनाथ जिनेन्द्राय जले नमः। निष्पान्ते स्वाहा। ओम ह्रं लघिमा विज्ञ रिद्युक्त श्री मुनिसुनाथ जिनेन्द्राय जले नमः। निष्पान्ते श्री मुनिसुनाथ जिनेन्द्राय जले नमः। निष्पान्ते स्वाहा। ओम ह्रं प्राक्तम विज्ञ रिद्युक्त श्री मुनिसुनाथ जिनेन्द्राय जले नमः। निष्पान्ते स्वाहा। ओम ह्रं ईसत विज्ञ रिद्युक्त श्री मुनिसुनाथ जिनेन्द्राय नमः। जले निष्पान्ते स्वाहा। ओम ह्रं वसित विज्ञ रिद्युक्त श्री मुनिसुनाथ जिनेन्द्राय जले नमः। निष्पान्ते स्वाहा। ओम ह्रं प्रतिघात विज्ञ रिद्युक्त श्री मुनिसुनाथ जिनेन्द्राय जले नमः। निष्पान्ते स्वाहा। ओम ह्रं अंतर ध्यान विज्ञ रिद्युक्त श्री मुनिसुनाथ जिनेन्द्राय जले नमः। निष्पान्ते ओम स्वाहा। ह्रं काम रूप विज्ञ रिद्युक्त श्री मुनिसुनाथ जिनेन्द्राय जले नमः। निष्पान्ते ओम ह्रं स्वाहा। नमस्तल गामी चाणक्य रिद्युक्त श्री मुनिसुनाथ जिनेन्द्राय जले नमः। निष्पान्ते ओम स्वाहा। ह्रं जल चाणक्रिया रिद्युक्त श्री मुनिसुनाथ जिनेन्द्राय नमः। जले निष्पान्ते ओम स्वाहा। ह्रं जंघा चाणक्रिया रिद्युक्त श्री मुनिसुनाथ जिनेन्द्राय जले नमः। निष्पान्ते ओम स्वाहा। ह्रं फल पुष्पत्त चाणक्रिया रिद्युक्त श्री मुनिसुनाथ जिनेन्द्राय जले नमः। निष्पान्ते स्वाहा। ओम ह्रं अग्निधूम चाणक्रिया रिद्युक्त श्री मुनिसुनाथ जिनेन्द्राय जले नमः। निष्पान्ते ओम स्वाहा। ह्रं मेघधारा चाणक्रिया रिद्युक्त श्री मुनिसुनाथ जिनेन्द्राय जले नमः। निष्पान्ते स्वाहा। ओम ह्रं तंतु चाणक्रिया रिद्युक्त श्री मुनिसुनाथ जिनेन्द्राय जले नमः। निष्पान्ते स्वाहा। ओम ह्रं ज्योतिष चाणक्रिया रिद्युक्त श्री मुनिसुनाथ जिनेन्द्राय जले नमः। निष्पान्ते स्वाहा। ओम ह्रं मरुत चाणक्रिया रिद्युक्त श्री मुनिसुनाथ जिनेन्द्राय जले नमः। निष्पान्ते स्वाहा। ओम ह्रं ओघ तप रिद्युक्त श्री मुनिसुनाथ जिनेन्द्राय जले नमः। निष्पान्ते स्वाहा। ओम ह्रं दीप तपा रिद्युक्त श्री मुनिसुनाथ जिनेन्द्राय जले नमः। निष्पान्ते स्वाहा। ओम ह्रं तप तपा रिद्युक्त श्री मुनिसुनाथ जिनेन्द्राय जले नमः। निष्पान्ते स्वाहा। ओम ह्रं महातपा रिद्युक्त श्री मुनिसुनाथ जिनेन्द्राय जले नमः। निष्पान्ते ओम स्वाहा। ह्रं घोर तपा रिद्युक्त श्री मुनिसुनाथ जिनेन्द्राय जले नमः। निष्पान्ते स्वाहा। ओम ह्रं घोर पराक्रम तपा रिद्युक्त श्री मुनिसुनाथ जिनेन्द्राय जले नमः। निष्पान्ते ओम स्वाहा। अघोर ब्रह्मचर्य तपा रिद्युक्त श्री मुनिसुनाथ जिनेन्द्राय जले नमः। निष्पान्ते स्वाहा। ओम ह्रं त्रियोग बल रिद्युक्त श्री मुनिसुनाथ जिनेन्द्राय जले नमः। निष्पान्ते स्वाहा। ओम ह्रं आमासस रिद्युक्त श्री मुनिसुनाथ जिनेन्द्राय जले नमः। निष्पान्ते स्वाहा। ओम ह्रं शलसस रिद्युक्त श्री मुनिसुनाथ जिनेन्द्राय जले नमः। निष्पान्ते स्वाहा। ओम ह्रं जल्लौसद रिद्युक्त श्री मुनिसुनाथ जले जिनेन्द्राय नमः। निष्पान्ते स्वाहा। ओम ह्रं मल्लौसद रिद्युक्त श्री मुनिसुनाथ जले जिनेन्द्राय नमः। निष्पान्ते स्वाहा। ओम ह्रं विप्रौसद रिद्युक्त श्री मुनिसुनाथ जिनेन्द्राय जले नमः। निष्पान्ते स्वाहा। ओम ह्रं सर्वौसद रिद्युक्त श्री मुनिसुनाथ जिनेन्द्राय जले नमः। निष्पान्ते स्वाहा। ओम ह्रं मुख निर्विस रिद्युक्त श्री मुनिसुनाथ जिनेन्द्राय जले नमः। निष्पान्ते स्वाहा। ओम ह्रं दृष्टि निर्विस रिद्युक्त श्री मुनिसुनाथ जले जिनेन्द्राय नमः। निष्पान्ते स्वाहा। ओम ह्रं दृष्टि विस रिद्युक्त श्री मुनिसुनाथ जिनेन्द्राय जले नमः। निष्पान्ते स्वाहा। ओम ह्रं आसी विस रिद्युक्त श्री मुनिसुनाथ जिनेन्द्राय जले नमः। निष्पान्ते स्वाहा। ओम ह्रं दृष्टि विस रिद्युक्त श्री मुनिसुनाथ जिनेन्द्राय जले नमः। निष्पान्ते स्वाहा। ओम ह्रं क्षीर श्राव रिद्युक्त श्री मुनिसुनाथ जिनेन्द्राय जले नमः। निष्पान्ते स्वाहा। ओम ह्रं मधु श्राव रिद्युक्त श्री मुनिसुनाथ जिनेन्द्राय जले नमः। निष्पान्ते ओम स्वाहा। ह्रं अमृत श्राव रिद्युक्त श्री मुनिसुनाथ जिनेन्द्राय नमः। जले निष्पान्ते ओम स्वाहा। ह्रं सर्पी श्राव रिद्युक्त श्री मुनिसुनाथ जिनेन्द्राय जले नमः। निष्पान्ते ओम स्वाहा। ह्रं अक्षिण महानिस रिद्युक्त श्री मुनिसुनाथ जिनेन्द्राय जले नमः। निष्पान्ते स्वाहा। अंतिम कलश ओम यरमक्षिण महालय रिद्धियुक्त श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। जले ॐ ह्रीं श्रीं क्लीं ऐं अर्हं बं मं हं शं तं पं बं बं मं मं हं हं शं शं तं तं पं पं झं झं झिं झिं छिं छिं द्रां द्रां द्रीं द्रीं द्रावय द्रावय नमोरते भगवते श्रीमते। ॐ ह्रीं क्रौं मं पापं खण्डय खण्डय जय जय दय दय पच पच पाचय पाचय। ॐ नमो रं झं झीं छीं हं सा जं वं रा या शा छां छीं छूं छे छै चौं चौं छं छा छीं ह्रां ह्रीं ह्रूं ह्रीं ह्रौं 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 ह्रं रा द्रां द्रीं द्रावय द्रावय। नमो रते भगवते श्रीमते ठाठास्माकं परम पूज्य प्रथम व्यापक श्रमण श्री समय सागर जी, श्री योग सागर जी, श्री नियम सागर जी, ज्ञानोदिति चैतन्य व्यापक श्रमण श्री शुद्धा सागरादि महाराज, समस्त भारत में जितने आचार्य मुनि are का छुलक छुलक संगे समस्त आरोग्यार्थम श्री रस्तु वृद्धिरस्तु तुष्टिरस्तु पुष्टिरस्तु शांतिरस्तु कांतिरस्तु कल्याणमस्तु स्वाहा। एवमस्माकं कार्यसिद्धार्थं श्रवणमार्थं श्रीमद्भगवत हर सर्वक परमेष्टि परम पवित्राय नमो नमः। अस्माकं श्रावक श्रेष्ठ श्रीमान मनीष जी, श्रीमती सरोज जी, अमित जी, श्रीमती सुमन जी, आयुषी जी, गोल्डी अरियंत समस्त गदिया परिवार, अजमेर निवासना श्रेष्ठ श्रीमान रिंकेश जी, लतिका जी, ग्रंथ जी, माही जी, क्रियान जी, क्यान जी जैन, दीपली दिलीप जैन, समस्त बगेरिया परिवार, खमरारा बांसवाड़ा निवासना समस्त परिवार के लिए मंगलमय शुभकामना। श्रावक श्रेष्ठ श्रीमान स्वराज जी, श्रीमती शशि जी, नवीन जी, स्वापी जी, रियान जी, दिव्यांग जी, रिया जी, समस्त परिवार के लिए बहुत बहुत मंगलमय शुभकामना। श्रेष्ठ राजेश जी, श्रीमती राजश्री जी, सौरभ जी, गुंजन जी, शुभम जी आदि जी जैन, समस्त परिवार सुख शांति एवं समृद्धि हेतु जोधपुर निवासना श्रेष्ठ श्रीमान बीरन जी, श्रीमती तारा रानी जैन, श्रीमान अभय कुमार, श्रीमती संजुला जैन, अक्षत जैन, अंशिका जैन, श्रेया जैन, रितेश जैन, लखनऊ निवासना पूरे परिवार के मंगल। श्रेष्ठी संजय जी, श्रीमती अंजू जी, स्वाति जी, प्रकृति जी जैन, दिल्ली निवासना समस्त परिवार। श्रेष्ठ उमेश जी, कल्पना जी, अभिषेक जी, शिल्पी जी, विवेक जी, सोनम जी, ओबिका जी, समज्ञा जी, नक्षी जी, समस्त सरा परिवार चंदेरी निवासना। श्रावक श्रेष्ठ जन कृतिका जैन, स्वादा छाया जी, खुशबू जी, अमीषा जी, प्रिया जी, विशाल जी, मनाली जी, काव्या जी, सुभा जी, कृतिका जी, मिश्का जी, मायरा जी, अर्चित जी जैन, डिलक्स पेट्रोल पंप पर सागर निवासना समस्त परिवार के लिए मंगलमय शुभकामना। श्रेष्ठ विनोद जी, संध्या जी, रोबन जी, निकिता जी, निशांत जी, निशांत रसी जी, वंशवृद्धि निशांत ऋषि राशि के लिए वंशवृद्धि के लिए विशेष मंगलमय शुभकामना। बैंकॉक निवासना परिवार शुभकामना। श्रावक श्रेष्ठ जन प्रशांत जी, दिनेश जी, सेंकी जी, अंशुल जी, मृग जी, अनुराग जी, ग्वालियर निवासना समस्त परिवार के लिए बहुत बहुत मंगलमय शुभकामना। श्री चंद्रशेखर जी, श्रीमती वर्षा जी, आदित्य जी, विराज जी, उदयगिर जी, पूना निवास श्रीमती कांता जी, मोहित जी, रितिका जी, सम्राट जी, दृष्टि जी, फिरोजाबाद निवास समस्त परिवार, विक्रम जी जैन, बेंगलुरु आरोग्यार्थम शीघ्र साधना समस्त प्रकार की विघ्न वादन। सीलचंद जी जैन, अजमेर नाहरली निवासना आरोग्यार्थम शीघ्र साधना समस्त प्रकार की विघ्न बाधा निवारण। पुण्यास जैन, छिंदवाड़ा जन्मदिन की मंगलमय शुभकामना। पुण्यास के लिए जन्मदिन की बहुत बहुत मंगल कामना शुभकामना। प्रतिभा जैन, सोनल जैन, समस्त परिवार मुजफ्फरनगर निवासना। कृषा जैन के जन्मदिन की शुभकामना। नरेंद्र कुमार जी, प्रभा जैन, वैभव जैन, रुचि जैन, आर्या जैन, बाकलीवाल परिवार कोटा निवासना समस्त परिवार के लिए मंगलमय शुभकामना। श्री शांति भट्टारक पाद प्रसादात सद्धर्म श्री बल आयु आरोग्य ऐश्वर्य अभिवृद्धिरस्तु। सद्धर्म सशिष्य परस्वर्गा प्रजंतुना। ओम वृषभद श्री वर्धमान पर्यंत चतुर्विंशति अनंत भगवंता सर्वज्ञ परमंगल दिया समस्त शांति परिवार मित्र च सिद्धिं तन्वन्तु सद्धर्म कार्य मित्र च सिद्धिं प्रच्छन्तुना। ओम नमरते भगवते श्रीमते श्रीमत् मासिथंगराय श्रीमद रत्नातरूपाय दिव्य तेजमूर्ते प्रभा मंडल मंडिताय द्वादश गण सतानंद चतुष्टाय सहिताय समोसरण केवल ज्ञान लक्ष्मी सुपिताय अष्टादुर्तताय षट गुण सहिताय परमेष्टि परमपताय सम्यक ज्ञान स्वयं सिद्धाय बुद्धाय परमात्मने परम सुखाय त्रिलोक में व्याप्त अनंत संसार चक्र परिमर्दनाय अनंत ज्ञान दर्शन विसुखताय त्रिलोक शंकराय सत्य ज्ञानाय शत मंडल मंडिताय ऋषि आरिका श्रावक श्राविका प्रमुख चतुर संगोपसर्ग विनाशनाय घाती कर्म शंकराय अस्माकं श्रावक श्रेष्ठ श्रीमान स्वराज कुमार जैन, श्रीमती शशि जैन, नवीन जैन, स्वापी जैन, श्रेयांश जैन, दिव्यांग जैन, रिया जैन समस्त परिवार के लिए मंगलमय परिवार सुख शांति समृद्धि आरोग्य तक मंगल काम शुभकामना। श्रेष्ठ जवान मनीष जी, श्रीमती सरोज जी, श्री अमित जी, श्रीमती सुमन जी, आयुषी जी, गोल्डी जी, अरहन जी, यश जी समस्त गदिया परिवार मेरे के लिए बहुत बहुत मंगलमय शुभकामना। रिकेन जी, लतिका जी, ग्रंथ जी, माही जी, क्रियान जी, कायान जी, दिलीप जी, बगेरिया परिवार खमरोबा बांसवाड़ा निवास समस्त परिवार राजेश जैन, राश्री जैन, सौरभ जैन, गुंजन जैन, शुभम जैन आदि जैन समस्त परिवार सुख शांति समृद्धि की मंगल कामना। जोधपुर निवासना सृष्टि वीरेंद्र कुमार जी, तारानंद अभय कुमार जी, श्रीमती संजुला जी जैन, अक्षत जैन, अंशिका जैन, श्रेया जैन, रितेश जैन, लखनऊ निवास समस्त परिवार संजय जी, श्रीमती अंजू जी, स्वस्ति जी, प्रकृति जैन, दिल्ली निवास समस्त परिवार उमेश जी, कल्पना जी, अभिषेक जी, शिल्पी जी, विवेक जी, सोनम जी, अभिका जी, समज्ञा जी, नक्ष परिवार नक्ष जी समस्त सराफ परिवार चंदेरी निवास समस्त परिवार के लिए शुभकामनाएं। श्री चंद्रशेखर जी, श्रीमती वर्षा जी, आतिथ्य जी, विराज जी, उदयगिर पुना निवासना श्रीमती कांता जी, मोजी, रितिका जी, सम्राट जी, दृष्टि जी, फुराबाद निवासना दृष्टि विनोद जी, संध्या जी, रोबन जी, निकिता जी, निशान जी, राशि जी की वंश वृद्धि के लिए विशेष मंगलमय शुभकामना। श्रेष्ठ कृतिका जी जैन, स्वाति छाया जी, खुशबू जी, अमीषा जी, प्रिया जी, विशाल जी, मनाली जी, काव्या जी, शुभा जी, कृतिका जी, मिशिका जी, मायरा जी, मायशा जी, हर्षित जी जैन, डीलक्स पेट्रोल पंप पर सागर के लिए बहुत बहुत मंगला। श्रीमान हेमंत जी, श्रीमती निकिता जी, कुमारी अनिता जी, दिलांश जी, लाभांशी जी, रिद्धि जी, शुभम जी, समस्त नेरी परिवार अजमेर के लिए बहुत बहुत मंगलमय शुभकामना। व्याधिम घनंतो व्याधिम घनंतो व्याधिम घिनंतु। श्रीजन अभिषेक सेवका नाम सर्व दोष रोग शोक भय पीड़ा विनाशनम भवतु। ओम नमरते भगवते प्रक्षीणा से दुष्कर्मशाय दिव्य तेज मूर्तये नमः। श्री शांतिनाथाय शांति कराय। सर्वविघ्न विनाशनाय, सर्व विनाशनाय, सर्पर्क छत्रपद्र विनाशनाय, सर्वरिष्ट शांति कराय। ओम राम ह्रीं ह्रूं रवरास्य रुसन्मां सर्वविघ्न शांतिं कुरु कुरु मा सतुष्टिं कुरु कुरु मा सपुष्टिं कुरु कुरु स्वाहा। मम कामं प्रतिकामं वलिकामं क्रोधं पापं वैरं च अग्निवायुभयं सर्वशत्रुविघ्नं सर्वोपसर्गं सर्वविघ्नं सर्वराजभयं सर्वचतुष्टभयं सर्वसिंहादिभयं सर्वग्रहभयं सर्वदोषव्याधिं डाम्रं च सर्वपरमन्त्रं सर्वात्मघातं परघातं च सर्वशूलरोगं कुक्षिरोगं अक्षिरोगं शिरोरोगं जररोगं हृदयरोगं मधुरोगं कर्णरोगं फंगस रोगं कैंसर रोगं लंपी रोगं समस्त रोगं च नरमारे सर्गजस्सुगो महिष्मारे सर्वासधान विचुतगुल पत्र पुष्प फल मारे सर्वाष्टमारे सर्वगुरुर वैताल साकनी डाकनी भयानी सर्वेदनीयम सर्वमोहिनीयम सर्वासमारे। अस्माकं श्रावक श्रेष्ठ श्रीमान स्वराज कुमार जैन, श्रीमती शशि जैन, नवीन जैन, स्वापी जैन, रियांश जैन, दिव्यांग जैन, रिया जैन समस्त परिवार के लिए बहुत बहुत मंगलमय शुभकामना। श्रेष्ठ श्रीमान मनीष जी, श्रीमती सरोज जी, श्रीमान अमित जी, श्रीमती सुमन जी, आयुषी जी, गोल्डी जी, अरिहन जी, यश जी समस्त गदिया परिवार के लिए बहुत बहुत मंगलम। साम्राज्य निवासना श्री रिंकेश जी, लतिका जी, ग्रंथ जी, माही जी, क्रियान जी, क्यायन जी, दिलीप जी जैन, बगरिया परिवार, खामीरा बांसवाड़ा निवास समस्त परिवार, राजेश जी, श्रीमान राजश्री जैन, सौरभ जैन, गुंजन जैन, शुभम जैन आदि जैन समस्त परिवार सुख शांति समृद्धि के लिए मंगलमय शुभम। जोधपुर निवास भय कुमार जैन, श्रीमती संजना जैन, पिताश्री श्री बीरन जैन, तलारानी जैन, अक्षन जैन, अंशिका जैन, श्रेया जैन, रितेश जैन, लखनऊ निवास संजय जी, श्रीमती अंजू जी, स्वस्ति जी, प्रकृति जैन, दिल्ली निवास उमेश जी, कल्पना जी, अभिषेक जी, शिल्पी जी, विवेक जी, सोनम जी, ओबिका जी, समज्ञा जी, नक्ष जी समस्त परिवार, चंदेना समस्त तीर्थरक्षक समस्त गोरक्षक समस्त विधानकर्ता परिवार मंगल शुभकामना। विक्रम जी जैन बेंगलुरु आरोग्यार्थम शीघ्र समस्त प्रकार की विघ्न बाधा निवार्थम। सीलचंद जी जैन अनारेली आरोग्यार्थम शीघ्र स्वास्थ्यार्थम। पुण्यांश जैन छिंदवाड़ा जन्मदिन की बहुत बहुत मंगलमय शुभ, पुण्यांश के लिए बहुत बहुत मंगल शुभ। पृथ्वी जैन, सोनल जैन समस्त परिवार मुजफ्फरनगर निवासना। त्रिषा जैन को जन्मदिन की बहुत बहुत मंगलमय शुभ। नरेंद्र कुमार जैन, प्रभा जैन, वैभव जैन, रुचि जैन, आर्य जैन, बागली परिवार कोटा निवासना समस्त परिवार के मंगल। जो भी टीवी और व्हाट्सएप के माध्यम से ज्ञानोदय की शांति समस्त परिवार शुभकामना। किसी परिवार को रोगी है, दुखी, किसी प्रकार से कष्ट में शीघ्र स्वास्थ्य आपकी मंगलमय शुभकामना। अशुभ कर्जन दुखानी, अशुभ कर्जन दुखानी, अशुभ कर्जन दुखानी, दुष्ट तान मंत्र तंत्र दृष्टि मिष्टि छल छिद्र दोषान सर्व दुष्ट देव दाना भी नन्हा सिंह दोषान सृष्ट क्लीन नागजनित विषयानि स्थावर जंगम वृश्चिक सर्पादि कर दोषान के दोषान सत्यमाटन विद्वेषन मोहन वशीकरण दोषान। ओम श्री दिगंबर जन ज्ञानोदिति छित नारी लस्य प्रसिद्धार्थम जगत प्रसिद्धार्थम समस्त निर्वाणकार संपन्नार्थम चक्रम विक्रम सत्य तेजो बल सौरवीर शांति पूरा पुरुष जीवानंद सृजनानंद सर्वव्यानंद सर्वगोकुलानंद राजानंद रामनगर कीट करबट मट्टा पत्तन संभानंद सर्वानंदनम कुरु कुरु स्वाहा। यस् सुखम त्रिश्लोकेषु व्याधि वृषम वर्जितम अभ्यंच रोग शस्त्रस्तु विधेयते। श्री शांतिरस्तु, शिवमस्तु, जयोस्तु, नित्यमारोग्यमस्तु। अस्माकं समस्त शांतिहारा परिवार के लिए मंगलमय शुभकामना। तुष्टिरस्तु, पुष्टिरस्तु, समृद्धिरस्तु, कल्याणमस्तु, सुखमस्तु, अभिवृद्धिरस्तु, दीर्घायुरस्तु, कुल गोत्र धन्दानि सदा सन्तु, सद्धर्म श्रीबलायु आरोग्य ऐश्वर्य अभिवृद्धिरस्तु। ओम ह्रीं श्रीं क्लीं ऐं शिवसना विद्याणवृताणं रं सब शांतिं कुरु कुरु सा। ओम ह्रीं श्रीं क्लीं ऐं शिवसना विद्याणवृताणं रं सब शांतिं कुरु कुरु सा। ओम ह्रीं श्रीं क्लीं ऐं शिवसना विद्याणवृताणं रं सब शांतिं कुरु कुरु स्वा। आयुर्वल्ली विलासं सकल सुखफलरूपं धीरं वीरं सर्वचित्कृतिं शुद्धिं वृद्धिं समृद्धि प्रदुच्चे प्रतापं कान्तिं शांति समाधि वृद्धता जगतां तमाम शांतिधारा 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 संपूजकानां प्रतिपालकनं तीन्द्र समान तपोधनानां देशस्य राष्ट्र पुरस्सराज्ञ करोतु शांति भगवत जिनेन्द्र, करोतु शांति भगवत जिनेन्द्र, करोतु शांति भगवत जिनेन्द्र। छत्र लें हाथों में। छत्रत्रयं तव विभाति शशाङ्क कान्ते उच्चैस्ततं स्थिगत भानुकर प्रतापं मुक्ताफलप्रकर वं प्रख्यापय स्त्रिजगता परमेश्वरत्रम्। ओम ह्रीं अष्टपदे छत्रत्रं स्थापयामि। चमरले कुन्दावदात चल चामर चारु शोभम विभ्राजते तव बपु कल धौत कांतम उच्च शुचि निर्झर वारि धारे उच्चस्तटं सुरगिरेर्विषात कौमम। ओम ह्रीं अष्टप्रतदे चमरदम स्थापयामि। अर्घले पानीय चंदन षदक्षत पुष्प पुंजय नैवेद्य दीपक शुदोप फल ब्रजैन कर्मष्टक क्रथन भीरमनंत शक्तिं संपूजयामि महशां महशा निदानम। ओम ह्रीं अभिषेकांते वृष्माद वीरंत अर्घम निरुपांति स्वाहा। पुष्पले हितीर्थ पानिज यशोधबली कृताश शुद्धोच्चदाच भव दुख महागदानम सद्भव्य जनित पंक कदम्ब कल्प यूयं जिना सतत शांति करा भवन्तु। ओम ह्रीं अभिषेकांते शांत्या दिव्य पुष्पांजलि छिपामि। मुकुट।